नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमस्ते कोणसंस्थाय पिङ्गलाय नमो नमः। नमः बभ्रूनिकाय च शनश्चराय ते नमः। नमस्ते सर्वभक्षाय भोक्त्रे चोग्राय ते नमः। नमो मन्दगते तुभ्यं निष्ठुराय नमो नमः। नमो दीर्घाय शान्ताय शुष्कवृत्तधराय च। नमो नित्यं शुधाताय दरिद्राय च वै नमः। नमो दुर्वारगात्राय स्थूलरोम्णे अथ वै नमः। नमः कण्ठनिभाङ्गाय शूराय च बलाय च। नमः शान्ताय रौद्राय कृष्णवर्णाय ते नमः। नमस्ते वृद्धरूपाय नित्यं तीव्राय वै नमः। एतास्तुतिं सनश्चर्य यः पठेत् श्रद्धान्वितः यं यं काम्यते कामं तं तं प्राप्नोत्य संशयम्।